श्री हनुमानष्टोत्तर शतनाम स्तोत्र। हनुमानंजना सूनुर धीमान केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्य सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्य प्रहर्षकः रावणाकंप्य सौमित्री नयन स्फुटवक्तिमान् अशोकवनिकाच्छेदी सीता वात्सल्य भाजनम् विषीदद्भूमितनयार् पितरा मांगुलीयकः चूडामणि समानेता राम दुःखापहारकः अक्षहन्ता विक्षतारिस् तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिस् सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्रावद्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलशुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्स्थिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्म महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिल जगद् वरदो वानराकृतिः भिक्षुरूप प्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधर हरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषण सुहृद्विभुः अनुकंपानिधिः पंपा तीरचारी प्रतापवान् ब्रह्मास्त्र हतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजनगन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यः पठेत्तस्य मारुति सम्प्रसीदति हनुमानंजना सूनुर धीमान केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्य सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्य प्रहर्षकः रावणाकंप्य सौमित्री नयन स्फुटवक्तिमान् अशोकवनिकाच्छेदी सीता वात्सल्य भाजनम् विषीदद्भूमितनयार् पितरा मांगुलीयकः चूडामणि समानेता राम दुःखापहारकः अक्षहन्ता विक्षतारिस् तृणीकृतदशाननः
कुल्याकल्पमहाम्भोधिः सिंहिका प्राणनाशनः सुरसा विजयोपायं वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्रावद्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलशुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्स्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्म महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशीकृताखिलजगद् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यः पठेत्तस्य मारुतिसम्प्रसीदति हनुमानञ्जनासूनुर्धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटवक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषीदद्भूमितनयार् पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिः सिंहिका प्राणनाशनः सुरसा विजयोपायं वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्रावद्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलशुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्स्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः
महान् महामधुरवाङ्म महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशीकृताखिल जगद् वरदो वानराकृतिः भिक्षुरूप प्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधर हरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भौमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजनगन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यः पठेत्तस्य मारुति सम्प्रसीदति हनुमानञ्जनासूनुर धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटवक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषीदद्भूमितनयार् पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता विक्षतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिः प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्रावद्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलशुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्स्तिसाशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्म महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशीकृताखिल जगद् वरदो वानराकृतिः भिक्षुरूप प्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधर हरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भौमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता
जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजन गन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यः पठेत्तस्य मारुति सम्प्रसीदति हनुमानञ्जना सूनुर धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटवक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषीदधभूमितनयार्पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिस् सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्रावद्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलशुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्स्थिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्म महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगद् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजन गन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यः पठेत्तस्य मारुति सम्प्रसीदति हनुमानञ्जना सूनुर धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति
रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटवक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनया पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिस् सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्रावद्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलशुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्स्थिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्म महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगद् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यः पठेत्तस्य मारुतिसम्प्रसीदति हनुमानञ्जनासूनुर धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटवक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषीदद्भूमितनया पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिस् सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्रावद्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च
वालानलशुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्स्तिसाशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्म महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशीकृताखिलजगद् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजनगन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यः पठेत्तस्य मारुतिसम्प्रसीदति हनुमानञ्जनासूनुर्धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटवक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषीदद्भूमितनयार् पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिस्सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्रावद्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलशुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्स्तिसाशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्म महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशीकृताखिलजगद् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः
भूमिधर हरो भूति दायको भूत सन्नुतः भुक्तिमुक्तिप्रदो भौमा भुजनिर्जित राक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषण सुहृद विभुः अनुकंपानिधिः पंपा तीरचारी प्रतापवान् ब्रह्मास्त्र हतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजन गन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यः पठेत्तस्य मारुति सम्प्रसीदति हनुमानञ्जना सोनुर धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षिसन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुटवक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषीदद्भूमितनयार् पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्षहन्ता विक्षतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिसिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्रावद्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलशुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्स्तिसाशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्म महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगद् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधर हरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भौमा भुजनिर्जित राक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषण सुहृद विभुः अनुकंपानिधिः पंपा तीरचारी प्रतापवान् ब्रह्मास्त्र हतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजन गन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां
वातात्मजयस्य यः अनुसन्ध्यः पठेत्तस्य मारुति सम्प्रसीदति। हनुमानञ्जना धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः। सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः। ब्रह्मदत्तवरो ब्रह्मा भूतो ब्रह्मर्षिसन्नुतः। जितेन्द्रियो जिताराति रामदूतो रणोत्कटः। सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः। रावणाकम्प्य सौमित्री नयनस्फुटवक्तिमान्। अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम्। विषीदद्भूमितनयार् पितरामाङ्गुलीयकः। चूडामणिसमानेता रामदुःखापहारकः। अक्षहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः। कुल्याकल्पमहाम्भोधिस् सिंहिका प्राणनाशनः। सुरसा विजयोपाय वेत्तासुरनरार्चितः। जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः। जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः। अस्रावद्यो राक्षसारिस् सेनापतिविनाशनः। लङ्कापुरप्रदग्धा च वालानलशुशीतलः। वानरप्राणसन्दाता वालिसोनुप्रियङ्करः। महारूपधरो मान्यो भीमो भीमपराक्रमः। भीमदर्पहरो भक्त वत्सलो भर्स्थिताशरः। रघुवंशप्रियकरो रणधीरो रयाकरः। भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः। अर्जुनध्वजवासी च तर्जिताशरनायकः। महान् महामधुरवाङ्म महात्मा मातरिष्वजः। मरुन्नुतो महोदार गुणो मधुवनप्रियः। महाधैर्यो महावीर्यो मिहिराधिककान्तिमान्। अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी। वशीकृताखिलजगद् वरदो वानराकृतिः। भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः। भूमिधरहरो भूति दायको भूतसन्नुतः। भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः। वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः। अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान्। ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः। जयवार्ताहरो जेता जानकी शोकनाशनः। जानकी राम साहित्य कारी जनसुखप्रदः। बहुयोजनगन्ता च बलवीर्य गुणाधिकः। रावणालयमर्दी च रामपादाब्जवाहकः। रामनामलसद्व्यक्तो रामायणकथाधृतः। रामस्वरूपविलसन् मानसो रामवल्लभः। इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यः पठेत्तस्य मारुति सम्प्रसीदति। हनुमानञ्जनासूनुर्धीमान् केसरिनन्दनः। वातात्मजो वरगुणो वानरेन्द्रो विरोचनः। सुग्रीवसचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः। ब्रह्मदत्तवरो ब्रह्मा भूतो ब्रह्मर्षिसन्नुतः। जितेन्द्रियो जिताराति रामदूतो रणोत्कटः। सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः। रावणाकम्प्य सौमित्री नयनस्फुटवक्तिमान्। अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम्। विषीदद्भूमितनयार् पितरामाङ्गुलीयकः। चूडामणिसमानेता रामदुःखापहारकः। अक्षहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः।
तृणीकृतदशाननः कुल्याकल्पमहाम्भोधिस् सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुतमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमालीरिपुरजम्भ वैरिसाध्वसनाशनः अस्रावद्यो राक्षसारिस् सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलशुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्स्थिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रहः अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्म महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगद् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिः पम्पा तीरचारी प्रतापवान् ब्रह्मास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामलसद्व्यक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यः पठेत्तस्य मारुतिः सम्प्रसीदति।